संस्कृत भाषा और संस्कृत साहित्य के प्रसार प्रचार हेतु महाराष्ट्र शासन द्वारा सन 1997 में नागपुर शहर के पास रामटेक की ऐतिहासिक नगरी में एक विश्वविद्यालय स्थापित हुआ। उसका नाम है कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालय। अपने हेतु की परिपूर्ति के लिए इस विश्वविद्यालय ने अनेक संकल्प रचे हैं। उसमें एक महत्वपूर्ण प्रकल्प ये भी है कि आधुनिक तकनीकी का सहाय लेकर दृक्श्राव्य माध्यम द्वारा 5 महाकाव्यों पर लघु चित्रफीत बनाई जाए। इस श्रृंखला की पहली कड़ी तो हमने कुमार संभवम की चित्रफीत बनाकर कर ही दी है। अभी हम दूसरी कड़ी में प्रवेश करते हैं जो कि रघुवंश पर आधारित काम होगा। महाकवि कालिदासस्य महाकाव्यद्वयं रघुवंशं कुमारसम्भवं चेति। तत्र रघुवंशं रघूणाम् अन्वयं निरूपयति। रघुकुलस्य राजानः नायकाः आसन्। तेषां नायकगुणानां परिचयेन आधुनिककालेपि आदर्शनायकत्वपरिचयः समाजे भवतु इति दृष्ट्या अस्य काव्यस्य परिचयः अत्यन्तम् आवश्यकः। अहं भवतां पुरतः ऐतिहासिकसंस्कृतमहाकाव्यं रघुवंशं प्रस्तौतुम् उपस्थितोऽस्मि। अस्य महाकाव्यान्तर्गतानां विषयाणां वाचिकं वर्णनम् अति कठिनमिति वयं जानीमः। तथापि वयं प्रयासं तु करवाम। क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः तितीर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम्। प्रथमम् अस्य रचयितारम् अधिकृत्य वक्तव्यं चेत् एवं वक्तुं शक्नुमः। तस्य वैयक्तिको विचारः तद्व्यक्तेः नम्रतायाः परिचायको भवति। महान् प्रभावशाली अपि तस्य सङ्कोचपूर्णदृष्टिकोणं तथा अस्मिन् कार्ये आत्मनः क्षमतायाः शङ्का च तस्य महत्त्वमेव उद्घोषयतः। आत्मनः प्रतिभया स अहङ्कारी नाभवत्। न केवलं तावत् अपि तु स्वस्य प्रतिभायां सन्देहोऽपि आसीत्, यस्मात् स निरन्तरम् आत्मसंशोधनं कुर्वन्नेव आसीत्। एवं महाप्रतिभाशालिनः कवेः कवित्वं यदा स्फुरति तदा तस्य कृतिः महती साहित्यरचना भवति। तदा रसिकानां मनस्सु सन्देहः भवति यत् काव्यं कवेः महत्त्वस्य प्रतीकः अथवा कविः काव्यस्य महत्त्वं वर्धयति। उत्तरं किमपि भवतु, परन्तु तथ्यम् एवमस्ति यत् साहित्यक्षेत्रं रघुवंशम् इति अनन्यसदृश्या साहित्यकृत्या अलङ्कृतम् अभवत्। इदं च साहित्योपहाररूपा पारम्परिकसम्पत् गतकालवर्तमानभाविश्रेणीनामपि गौरवाय कल्पते। रघूणाम् अन्वयं वक्ष्ये तनुवाग्विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः। कवि कुलगुरु कालिदास इन्होंने बहुत साहित्य निर्माण किया है, लेकिन रघुवंश महाकाव्य इसमें एक अनुपम कलाकृति है। इस कलाकृति के मंगल चरण में ही इस कवि की प्रतिभा का एक अनुपम दर्शन हमें मिलता है। वो लिखते हैं, वागरथा विव संपृक्तौ वागरथ प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ। जो उपमा उन्होंने यहाँ चुनी है उसमें तत्वज्ञान है, उसमें भारत का विचारधारा का दर्शन है, वैदिक विचारधारा का एक प्रकटन है। वाक अर्थ यानी वाणी और शब्द और अर्थ ये जितने संयुक्त है, संपृक्त है, उतने ही संपृक्त जो पार्वती और परमेश्वर महेश्वर है। मतलब शब्द और अर्थ जैसे जुड़े हुए हैं वैसे ही वो जुड़े हुए हैं। और इस विश्व में जब विश्व का सर्जन के बारे में हम सोचते हैं तो यहाँ प्रकृति और परमात्मा वैसे ही जुड़े हुए हैं। मतलब आज जिस विश्व को हम देखते हैं, महसूस करते हैं, अनुभव करते हैं, उस विश्व में हमें ये दर्शन होता है कि परमात्मा और प्रकृति एक साथ साथ चल रहा है, जुड़े हुए हैं। संत ज्ञानेश्वर ने इसे ही चिद्विलास कहा है।
इसका बहुत सुंदर वर्णन हमें ज्ञानेश्वरी में मिलता है। ऋग्वेद में एक मंत्र आता है, द्वा सुपर्णा सयुजा सखाया समानम वृक्षम परिशस्व जाते तयोरण्यः पिप्पलम स्वाद्वती अनश्नन अन्यः अभिचाकशीति। इस विश्व में हमें तीन पदार्थों का स्पष्टतया दर्शन होता है, परमात्मा, प्रकृति और जीवात्मा। इसका सुंदर वर्णन यहाँ इस वेद मंत्र में आया है। द्वा सुपर्णा सयुजा सखाया समानम वृक्षम परिशस्व जाते। ये दो पक्षी रूपक के स्वरूप में बताया है, एक ही वृक्ष पे बैठे हैं, प्रकृति रूपी वृक्ष के ऊपर, और एक तो इस फल को खा रहा है, उसका स्वाद चख रहा है। दूसरा जो है, जो ईश्वर है, अनश्नन अन्यः अभिचाकशीति, वो निरीक्षण कर रहा है। ये पूरा विश्व दृश्य जगत जो है वो प्रकृति से बना हुआ है। और वही बात यहाँ कवि कालिदास जी कहते हैं। ये बताने का मतलब इतना ही है कि इस कवि का चिंतन विश्व कितना प्रगल्भ था, कितना व्यापक था, उनका जीवन का दर्शन वेदों से जुड़ा हुआ है। रघुवंशस्य अयं प्रथम श्लोक एव तस्य प्रतिभाम्, आत्मविश्वासं, कौशलं च दर्शयति। एतावत् प्रतिभाशाली सन्नपि कालिदासः अतीव नम्रतया काव्यबन्धनकार्ये सफलतां प्रार्थयति भगवन्तम्। कथं न कुर्यात्, प्रतिभाशालिनोऽपि रघुवंशरचनाद्वारा 19 सर्गेषु कतिपयानां राज्ञां सुन्दरवर्णनं स्वयं बृहत् तथा कठिनम् उत्तरदायित्वं भवत्येव। एतच्च कार्यं कस्यापि साधारणव्यक्तेः कृते असाध्यमेव, परन्तु कालिदासः इदं काव्यं सफलतया विरचय्य लोके एतत् काव्यम् अनश्वरं व्यदधात्। कुत आगतः? कुतो वा एतावत् ज्ञानमलभत? स कथम् एवं महान् कविः अभूत्? कालिदास विश्वविख्यात कवि होने के बावजूद भी उनके जीवन के विषय में ज़्यादा परिचय नहीं मिलता। उनका जन्मस्थल कौन सा था, उनका कार्यस्थल कौन सा था, उनकी जन्मतिथि क्या थी, इन विषयों की चर्चा सदियों से चल रही है। इसके बारे में कपिलाजी वात्स्यायन का एक बहुत अच्छा वक्तव्य है। उन्होंने कहा है कि इनकी जानकारी नहीं मिलती, इस अभाव का कारण कवि के मन में होने वाला इतिहास बोध का अभाव नहीं है, मगर जब कवि कविता करने जाता है तो उसका किंचित मात्र भी होने वाला अहंकार विगलित हो जाता है। वह खुद को देश काल से अलग नहीं रखता जो कृतियों का देश काल रहता है। अतः निजी देश काल का उल्लेख करना उनके लिए महत्वपूर्ण बात नहीं रहती। इसी कारण कालिदास जी हो या अन्य संस्कृत कवि हो, उनके बारे में उनके खुद की रचनाओं में कोई जानकारी नहीं मिलती। कालिदासस्य रचनासु तस्य जीवन संबंधी सूचनाः न सन्ति, तथापि तस्य काव्येषु वर्णितान् सन्दर्भान् घटनाश्च सश्रद्धं परिशील्य तत् समाजस्य स्थितिं तथा तस्य जीवितं च अधिकृत्य किञ्चित् अनुमातुं शक्नुमः। काचिन् मुखोक्तकथानुसारं कालिदासस्य जन्म कस्मिंश्चित् ब्राह्मणकुटुम्बे अभवत्। बाल्ये एव तस्य पितरौ दिवङ्गतौ, सोऽपि अनाथो बभूव। कश्चित् गोपालः तं पर्यपालयत्। तस्य 18-19 वयः पर्यन्तं सः अनभ्यस्तविद्यः मूर्खश्चासीत्। तत्सम्बन्धिनी कथैका एवं वर्तते यत् सः स्वेनोपविष्टां शाखामेव चेत्तुम् उद्युक्तः सन् छेदनसमये केनापि न्यवार्यत इति। पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासा अद्यापि तत्तुल्य कवेरभावात् अनामिका सार्थवती बभूव। भारतवर्षस्य इतिहासः कतिपयसहस्रपुरातनः अस्ति। कालिदासस्य कालात् पूर्वमेव माकिं 300 वर्षाणाम् इतिहासः चरित्रपुटेषु दृश्यते। उन्नतसंस्कृतेः, समाजस्य प्रगतेः, अभिलषणीयजीवनस्तरस्य च उदाहरणानि चरित्रपुटेषु सर्वत्र प्रकीर्णानि दृश्यन्ते।
विश्वस्यते यत् कालिदासः स्वस्य जीवने नैकान् महाराजान् दृष्टवान् आसीत्। पुनः सः रघुवंशमेव किमर्थम् अचिनोत्? सोऽहमाजन्म शुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम् यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथापराधदण्डानां यथा कालप्रबोधिनाम् त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम्। मुझे सब महाकाव्यों में रघुवंश सबसे अधिक पसंद है, क्योंकि उसमें राजा कैसे होने चाहिए इसका एक प्रकार से प्रारूप बताया है और माध्यम स्वीकारा है रघुवंश में उत्पन्न हुए राजाओं का। पहला राजा दिलीप, लेकिन सब उनका वर्णन करने के पहले सब राजाओं के, रघुवंश के राजाओं के कुछ गुण बताए हैं जो आज भी प्रसंगोचित है, कालोचित है। एक है आफलोदय कर्मणाम, यानी जब तक फल नहीं मिलता तब तक कर्म छोड़ते नहीं थे। समुद्र क्षितीशानाम, उनका राज्य समुद्र तक फैला हुआ था, यानी हिमालय से लेकर समुद्र तक, पूर्व में कामरूप तक यानी आज के आसाम तक, और पश्चिम में आज के ईरान तक पारसिकों के साथ में राजा रघु की लड़ाई हुई थी और पारसिकों पर उन्होंने विजय प्राप्त की थी। दिलीप राजा का वर्णन जो किया है तो उसका राज्य का वर्णन बड़ा विचित्र है, एक प्रकार से आकर्षक है, मनोरंजक भी है, और आदर्श क्या होना चाहिए इसका भी उसका उदाहरण है। तपश्चर्या के बाद, नंदिनी की सेवा करने के बाद में दिलीप को रघु नाम का पुत्र हुआ तो उसके आनंद के उपलक्ष्य में उसने सब कैदियों को छोड़ने की आज्ञा दी। लेकिन बात यह थी कि जेल खाने थे लेकिन कैदी ही नहीं था। न संयतस्तस्य बभूव रक्षितुर विसर्जयेद्यं सुतजन्म हर्षितः, सुतजन्म से हर्षित होकर, आनंदित होकर जिनको रिहा करे ऐसा कोई बंदी ही नहीं था। ये उसकी एक विशेषता है। राजा शब्द की कालिदास ने एक विचित्र प्रकार की व्युत्पत्ति दी है कि राजा प्रकृति रंजनात्, यानी राजा जो पदवी उपाधि रघु को मिली वो अनवर्थक थी, क्योंकि वो प्रकृति यानी प्रजा का ही रंजन करने में व्यस्त रहता था और सारी उसकी जीवन है, सारा जीवन काल प्रजा के आनंद के लिए, प्रजा के सुख के लिए खर्च हुआ, इसलिए वो राजा यह नाम जो है वो उन्होंने यथार्थ किया। तो इस प्रकार रघुवंश के अनेक राजाओं का वर्णन किया है। रघुवंशस्य सर्वेपि राजानः स्वेषां शासनकाले प्रजाहितार्थमेव कार्यनिरता आसन्। तेषां सांसारिकजीवनं केवलं कुलवृद्ध्यर्थं तथा स्वधर्मनिर्वहणाय सन्तानप्राप्त्यर्थम् आसीत्। साहसिकतया युद्धास्तैरयुध्यथ स्वस्य राज्यस्य महिमानं बहुदूरपर्यन्तं प्रापयितुं। सत्यस्य पालनार्थं तथा सम्मानार्थं ते मितभाषिणः अवर्तन्त। ते दीनदरिद्रजनानाम् उपकारार्थम् उद्धरणार्थं च सम्पत्तिं माहरन्। एवं काचित् घटना राज्ञः रघोः जीवने घटिता। स विश्वजितमाजुह्वे यज्ञं सर्वस्वदक्षिणम् आदानं हि विसर्गाय सतां वारिमुचामिव। तमध्वरे विश्वजिति क्षितीशं निःशेषविश्राणितकोशजातम् उपात्तविद्यो गुरुदक्षिणार्थं कौत्सः प्रपेदे वरतन्तु शिष्यः। भो राजन्, अधुना क्रतुः समाप्तः।
अस्माकं राज्यस्य विकासाय सर्वासामपि दिशाम् आक्रमणम् अहम् अकरवम्। अस्माकं सैन्यम् एकस्यानन्तरमन्य इति सर्वानपि राज्ञः पर्यभावयत्। एवं दिग्विजयानन्तरं जितानां सर्वेषामपि राज्ञां राज्यानि तेषां शासनं च तेष्वेव समर्पितानि। अनन्तरम् अत्र विश्वजिद्यज्ञं संवृत्तम्। साम्प्रतं मया विजितं सर्वमपि धनं साधारणजनेषु वितर्यते। राजन्, अत्र भवतः आज्ञानुसारं सर्वमपि धनम् अधुना जनेषु वितर्यते। प्रजानां सुखशान्ति सर्वोपरि भवति। महाराज, कौत्सः आगतः। अत्र भवतः आज्ञा अस्ति चेत् तम् अन्तरानयामि। नैव नैव, अत्र भवतां स्वागतं कर्तुं वयं स्वयं तत्र गच्छामः। वीतहिरण्मयत्वात् पात्रे निधायार्घ्यम् अनर्घशीलः श्रुतप्रकाशं यशसा प्रकाशः प्रत्युज्जगाम अतिथिम् आतिथेयः। रघुः महता आदरेण कौत्सं यज्ञशालायाम् उपावेशयत्। राजा रघुः चिन्ताधीनः अभवत्। कौत्साय धनं कथं ददामि? झटित्येव कोऽपि उपायः तस्य मनसि स्फुरितः। सः कुबेरमाक्रम्य तद्धनमाहर्तुं निर्णिनाय। आत्मनः युद्धसामर्थ्ये रघोः यावद्विश्वासः तावदेव कुबेरस्यापि तस्योपरि विश्वासः आसीत्। कुबेरः यदा रघोः आक्रमणोद्यमवार्ताम् अशृणोत् तदा स भीतो जातः। तस्मात् सः रघोः भण्डारं स्वर्णमुद्राभिः अपूरयत्। राजा रघुरपि तस्योपरि आक्रमणस्य आशयं तत्याज। प्रातः प्रयाणाभिमुखाय तस्मै सविस्मया कोशगृहे नियुक्ताः हिरण्मयीं कोशगृहस्य मध्ये वृष्टिं शशंसु पतितां नभस्तः। राजा अशेषं धनं कौत्साय ददौ, परन्तु कौत्सः यावद्धनं गुरुणा अपेक्षितं तावदेव स्वीचकार। एवं राजा रघुः स्वस्य कुलस्य कीर्तिं प्रतिष्ठां च ररक्ष। जनस्य साकेतनिवासिनस्तौ द्वावप्यभूताम् अभिनन्द्य सत्त्वौ गुरुप्रदेयाधिकनिस्पृहोऽर्थी नृपोऽर्थिकामाद् अधिकप्रदश्च। सर्गबंधो महाकाव्यम। महाकाव्य में सर्गों की रचना होनी चाहिए। वैसे तो कम से कम 8 सर्ग होना अनिवार्य है। 10 या 10 से ज़्यादा हो तो वो आदर्श है। रघुवंश महाकाव्यम् 19 सर्गैः विभक्तमस्ति। 8 सर्गेषु राज्ञः दिलीपादारभ्य अजपर्यन्तं राजश्रेण्याः वर्णनम् अस्ति। प्रथमद्वयोः सर्गयोः राज्ञः दिलीपस्य, तृतीय-चतुर्थसर्गयोः राज्ञः रघोः तथा पञ्चमाद-अष्टमसर्गपर्यन्तं राज्ञः अजस्य च वर्णनानि सन्ति। अजस्य वर्णनसन्दर्भे तस्य पराक्रमस्य, भोजराजस्य राजधानीं विदर्भदेशं प्रति यात्रायाः तथा इन्दुमत्याः स्वयंवरस्य च सविस्तरं सुन्दरं वर्णनं विदधाति कविः। नवम-दशमयोः सर्गयोः राज्ञः दशरथस्य, राज्ञः श्रीरामस्य च जन्मादीनां कथाः वर्ण्यन्ते। 11 सर्गात् 15 सर्गपर्यन्तं श्रीरामस्य कथा वर्ण्यते। 15 सर्गे लवकुशयोः द्वारा रामायणकथायाः गानरूपं वर्णनं विदधाति। रामस्य मधुरं वृत्तं गायन्तौ मातुरग्रतः तद्वियोगव्यथां किञ्चित् शिथिली चक्रतुः सुतौ। 16 सर्गे लवकुशयोः कथे तथा कुशस्य कुमुद्वत्या सह विवाहस्य च वर्णनमस्ति।
17 सर्गे अतिथिराजस्य वर्णनं विधीयते। अग्रे 18-19 सर्गयोः राज्ञः निषदात् अग्निवर्णपर्यन्तम् 21 राज्ञां कथाः विव्रियन्ते। विभिन्नसन्दर्भेषु एतेषां नाममात्रवर्णान्येव सन्ति। रघुवंशस्य अन्तिमः राजा अग्निवर्णस्य पुत्र इति विश्वस्यते, परन्तु महाकाव्ये तस्य वर्णनं न वर्तते। रघुवंश के द्वारा जब कोई छात्र संस्कृत पढ़ता है तो उसे अवश्य ललित मधुर भाषा कैसी रहती है ये स्पष्ट पता चलेगा। और एक बात है कि इसमें जिन गुणों का वर्णन कालिदास ने किया है उनमें खास करके आकार सदृश प्रज्ञा, प्रज्ञा सदृश आगमः, आगमे सदृश आरंभः, आरंभ सदृश उदयः, इतना कहकर एक व्यक्ति तक सीमित न करते हुए उन्होंने सारे व्यक्तियों को, सारे मनुष्यों को एक उपदेश दिया है। और जब हम रघुवंश के अलग अलग सर्गों को पढ़ते हैं तब हमारे ध्यान में आता है कि मनुष्य समाज को आवश्यक मूल्य उन्होंने अलग अलग जगह में दिया है। भिन्न रुचिरिः लोकः, ये जो वाक् प्रचार है अभी समाज में प्रसृत है, समाज संस्कृत समाज में, वो भी रघुवंश से लिया गया है। और इतना ही नहीं, प्रतिबध्नाति ही श्रेयः पूज्य पूजा व्यतिक्रमः, ये कहकर कालिदास हमको बताते हैं कि जब पूजनीय व्यक्तियों की पूजा नहीं की जाती, सत्कार आदर नहीं किया जाता, तो वो अपने श्रेयस को प्रतिबंधित कर देता है। रघुवंशं न केवलं सुन्दरमेकं काव्यम् अपितु त्रेतायुगस्य आलोकश्च। राज्ञां कथाकथनेन सह राज्यस्य भूप्रदेशस्थानं, कालः, विस्तारश्च काव्ये उल्लिखिताः। एतेषाम् उल्लेखनार्थं कालिदासः वेदपुराणादीनाम् अध्ययनं कृतवान् अस्ति। तस्मादेव रघुवंशस्य पठनात् रामायणकालस्य भौगोलिक ऐतिहासिकस्थितिम् अनुमातुं शक्नुमः। राजा रघुः स्वस्य राजधान्याः अयोध्यायाः पूर्वदिशः स्वस्य दिग्विजयम् आरेभे। निर्जलप्रदेशान् सजलान् कुर्वन्, नदीषु सेतूः बध्नन्, निबिडारण्यानि विच्चित्य प्रकाशमयमार्गान् निर्माय सः अग्रे गच्छन् आसीत्। अन्ते सः तालवनावृत्तं सुन्दरं सागरतीरं प्राप्नोत्। तत्र द्वीपदेशस्य राज्ञा सह युद्धमभवत्। वङ्गान् उत्खाय तरसा नेता नौसाधनोद्यतान् निचयान् जयस्तम्भान् गङ्गास्रोतोऽन्तरेषु सः। तं विजित्य सः वङ्गराजानां राज्यं प्राप। गङ्गानद्यावृतद्वीपेषु स्वस्य विजयस्तम्भम् अस्थापयत्। अनन्तरं कपिशानदीं तीर्त्वा उत्कलं प्राप्य विजित्य सः कलिङ्गदेशं ययौ। कलिङ्गराजं पराजित्य महेन्द्रपर्वते स्वस्य राज्यम् अस्थापयत्। प्रतिजग्राह कालिङ्गः तमस्त्रैर्गजसाधनः, पक्षच्छेदोद्यतं शक्रं शिलावर्षीव पर्वतः। ततः दक्षिणदिशं प्रति प्रातिष्ठत। सः कावेरीं तीर्त्वा मलयपर्वतम् अतिक्राम्य ताम्रपर्णीनद्याः सागरसङ्गमप्रदेशे पाण्ड्यवंशराजम् अजयत्। पर्वतम् उल्लङ्घ्य केरलमपि जितवान्। अथ मुरलानदीं लङ्घयित्वा पारसदेशं गत्वा यवनैः सह अयुध्यत। दिशि मन्दायते तेजो दक्षिणस्यां रवेरपि, तस्यामेव रघोः पाण्ड्याः प्रतापं न विषेहिरे। अन्ते हूणानपि विचित्य उत्तरस्यां दिशायां स्थितं काम्बोजदेशं जित्वा हिमालयं प्राप। तत्र उत्सवसङ्केतनामकं गणं जित्वा लोहितनदीं तीर्त्वा कामरूपदेशस्य राजानम् आचक्राम। तं विजित्य अयोध्यां प्रत्याजगाम च। राज्ञः अजस्य स्वयंवरप्रसङ्गः अधुना अस्मान् अन्यराज्यं नयति। तस्मिन् प्रयाणे तत्रत्यानां भौगोलिकसामाजिकस्थितीनां सूचनाः लभन्ते। यात्राविवरणे प्रकृतिसौन्दर्यं, तत्रत्यानां सस्यजालानां, मृगादीनामपि उल्लेखः दृश्यते। एवं कालिदासः नैकानां प्रदेशानां विस्तरचित्रणं कृतवान् आस्ते। एतेषु वर्णनेषु तत्प्रदेशस्य सामाजिकस्थितेः ज्ञानं लभते। कालिदासः स्वस्य काव्ये यस्य समाजस्य स्थितिं वर्णयति स समाजः अद्यतनसमाजात् नूनम् उन्नतस्तरीयः आदर्शवांश्च आसीत्। तस्मिन् काले
पारम्पर्यानुसारम् उपनयनानन्तरं बालाः गुरुकुले उषित्वा विद्याभ्यासम् आरभन्ते स्म। विद्यार्थिषु श्रवणावगमनयोः धारणायाः अनन्तरं परस्परं मिलित्वा चर्चां कर्तुमपि क्षमता आवश्यकी। सा क्षमता एव विद्यार्थिनः अर्थज्ञानादीनाम् आत्मसात्करणे उपकरोति। रघुवंशे स्त्रीणां वर्णनम् अत्यन्तम् आकर्षकं गौरवयुक्तं च दृश्यते। तस्मिन् काले स्त्रीणां समाजे स्थानं कीदृशम् आसीदिति कतिपयसन्दर्भेषु घटनासु च व्यज्यते। सञ्चारिणी दीपशिखेव रात्रौ यं यं यतीयाय पतिं वरासा नरेन्द्रमार्गाट् इव प्रपेदे विवर्णभावं ससभूमिपालः। इन्दुमत्याः स्वस्य पत्युः चयनार्थं स्वातन्त्र्यमासीत्। राजानः सर्वे स्वेषां परिचयं दत्त्वा इन्दुमत्याः निर्णयं श्रोतुं प्रतिपालयन्ति स्म। कस्यापि राज्ञः रथे यदि तस्य पत्नी च आसीत्, रथाद् अवतरणसमये राजा प्रथमम् अवतीर्य पत्न्याः साहाय्यं करोति स्म। तत् सामाजिकसभ्यतायाः एकं वैशिष्ट्यमासीत्। सीतायाः परित्यागानन्तरं वाल्मीकिः राज्ञः रामस्य विरोधं यत् करोति, स विरोधोऽपि अस्याः एव सभ्यतायाः प्रमाणं भवति। समाजः सहस्राधिकवर्षेभ्यः प्रगतः विकसितश्चासीत्। अस्माकं संस्कृतिरपि अत्युन्नता आसीत्। अन्यसंस्कारस्य प्रभावः समाजस्योपरि नैवाभूत्। कालिदासस्य कालात् किञ्चित् पूर्वम् अश्वघोष इति कविः बौद्धधर्मस्य प्रचारणार्थं संस्कृतभाषायां बुद्धचरितम् अलिखत्। तस्मात् बौद्धधर्मस्य प्रचारः समारभत। एवं सनातनधर्मस्य प्रचारणार्थं कालिदासोऽपि स्वस्य रचनासु वैदिक अनुष्ठानानि शास्त्रीयरूपेण अवगमयितुं स्वयं प्रायतत। एष च प्रयत्नः अतीव सूक्ष्मः सन्तोषजनकश्च। आर्यसमाजः यागयज्ञाधारित आसीत्। राजा सर्वान् अपालयत्। लघु वा बृहद्वा कार्यं सर्वेभ्योऽपि उपलब्धिभ्यः पूर्वं पश्चाद्वा यज्ञस्य आयोजनं साम्प्रदायिकमासीत्। नाम तु धर्मस्य, परन्तु विज्ञानं प्रतिगृहम् अविलसत्। तस्मात् प्रत्येकविधेः स्पष्टीकरणम् आवश्यकं नाभवत्। धनलोभः नासीत्। धनं केवलं किञ्चन साधनम् आसीत्। तच्च सीमितद्रव्याणां कृते उपयुज्यते स्म। तस्मिन् काले विद्यायाः एवं पराक्रमस्यैव प्राधान्यं कल्प्यते स्म। राजा धार्मिकविधिना एव क्रतून् याज। स कालः कार्षिकवृत्तिप्रधानमासीत्। कृषिकर्म, कार्षिकाणां कृते क्षेमपद्धतीनाम् आयोजनं तथा तेषाम् उपयोगिसाधनानां दानं राज्ञः उत्तरदायित्वमासीत्। यज्ञान्यपि अस्यैव भागः आसीत्। यज्ञसमये नैकानां वस्तूनाम् आहुतिः दीयते स्म। आहुतिरूपेण अनेकवस्तूनि, तेषु घृतं, दुग्धं, दधि, अन्यखाद्यवस्तूनि तथा विविधानि औषधीनि अपि अन्तर्गतानि आसन्। यज्ञं प्रायः सामूहिकं कार्यमासीत्। राज्ञः यज्ञकुण्डं मध्ये, तत्परितः अन्ये च कुण्डानि विधीयन्ते स्म। तेभ्यः प्रसृतः पवित्रधूमः वायोः शुद्धीकरणे समर्थः आसीत्। तस्मादेव धूमात् मेघोत्पादनस्यापि सम्भावना अधिका जायते स्म। कार्षिकवृत्तेः कृते सर्वप्रधानमासीत् वृष्टिः। राज्ञा श्रद्धया एतेषां व्यवस्था क्रियते स्म। रघुवंशमहाकाव्ये राजा रघुः दिग्विजयानन्तरं विश्वजिन्नामकं यज्ञं याच। दिग्विजययात्रायां जितं सर्वमपि प्रजासु विन्ययुन्त। यज्ञसमये दानेन प्रजानां तोषणमपि यज्ञस्य एकम् अन्यत् कारणम् आसीत्। रघुवंशे सर्वत्र वैज्ञानिकता प्रकटा दृश्यते। प्रायः कालिदासः स्वस्य काव्यद्वारा लोकाय धर्मान्तर्निहितं विज्ञानं बहिः प्रकटयितुमेव प्रायतत इति भाति। उदाहरणाय दिलीपः पत्नी सुदक्षिणा च पुत्रप्राप्त्यर्थं व्रतमाचरतः। यदा तौ वसिष्ठस्य आश्रमं प्रापतुः सुदक्षिणा गर्भधारणे क्षमा नासीत्। वसिष्ठः तयोः राजकीयप्रासादजीवनं विवर्ज्य तत्र तस्य आश्रम एव उषितुम् आज्ञापयत्। राजानं दिलीपं
पुरा कामधेनुः सुरभिः शशाप तस्मादेव तस्य पुत्रप्राप्तिः नाभवत्। अत्र कथायाः आवरणे विज्ञानं निलीनमस्ति। वसिष्ठः राजानं दिलीपं सुदक्षिणां च स्वस्य आश्रमे निवासयन् कामधेनोः पुत्रीं नन्दिनीं परिचर्य व्रतमाचरितुम् उवाच। नन्दिनी यदा प्रबुध्यते तदा प्रबुध्य यदा सा भोजनम् अन्विष्य वनं गच्छति तदा ताम् अनुगच्छन्तौ तस्या भोजनानन्तरम् एव भुक्त्वा आदिनं तस्या सेवायां निरतौ तौ व्रतमाचरताम्। तस्याः कुरन्यासपवित्रपांसुम् अपांसुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत्। एवं 21 दिनानि यावत् तौ नन्दिन्याः सेवाम् अकुरुताम्। तस्मिन् समये एकदा नन्दिनी मायया कञ्चन सिंहं निर्माय राज्ञः परीक्षाम् अतनोत्। सिंहः नन्दिनीं खादामीति स्वस्य उद्देशं राजानम् अवदत्। राजा दिलीपः आत्मनः प्राणान् समर्प्य तां नन्दिनीं रक्षितुम् उद्युक्तो अभवत्। तस्य भक्त्या नन्दिनी प्रसन्नाभूत्। सा च राज्ञे वरम् अदात् पराक्रमी पुत्रो भविष्यतीति। तस्मिन् काले ऋषयः सर्वे सद्गुणसम्पन्नाः कलानिपुणाश्च आसन्। वैद्यशास्त्रज्ञानमपि आसीत् तेषाम्, यस्मिन् शरीरशास्त्रमपि अन्तर्गतम् आसीत्। प्रायः वसिष्ठः केनापि वैज्ञानिककारणेनैव तौ राजकीयविलासपूर्णं जीवनम् अपवार्य आश्रमे उषितुम् उपदिष्टवान् स्यात्। नन्दिन्याः दिनचर्यायाः श्रद्धया अनुकरणेन राज्ञ्याः सुदक्षिणायाः शरीरम् आरोग्यपूर्णम् अभवत् तथा गर्भधारणक्षमं च अभवत्। तौ कान्तारे नन्दिनीम् अनुगत्य आदिनम् ओषधीनाम् अपूर्ववनस्पतीनां च समीपे अवर्तेताम्। औषधिगुणयुक्ते अन्तरिक्षे तथा वसतोः तयोः स्वास्थ्ये अनुकूलप्रभावः जातः। नन्दिनी यदा वत्सं स्वस्य क्षीरं पाययति स्म तदा तद्दर्शनेन राज्ञा अपि मातृत्वं ममता च प्रास्फुरत् प्रायः। एवं महर्षिः वसिष्ठः मनःशास्त्ररीत्यापि सुदक्षिणाम् उपाचरत्। रघुवंशस्य प्रणयनात् अधुना 200 वर्षा अतीताः। अधुना रघुवंशं नाम काव्यम् अध्ययनक्षेत्रमात्रे विलसति। परन्तु विचारणीयोऽयम् अंश एष यत् यस्य रचना 200 वर्षात् पूर्वम् अभवत्, यस्य अन्तर्भूताः कथाः 500 वर्षेभ्यः पुरातनाः, तत्काव्यम् अद्यापि लोकस्य विभिन्नकोणेषु जनाः अतीव श्रद्धालवः सन्तः गम्भीरतया किमर्थं पठन्ति? एतेषु महाकाव्येषु किमस्ति यत् वाचकान् स्वस्य दिशं प्रत्याकर्षति? प्राचीनसंस्कृतेः इतिहासस्य समाजस्य चित्रणैः पूर्णानि एतानि महाकाव्यानि केवलम् अध्येतॄणां कृते एव वा? अथवा सामान्य जनानां कृतेऽपि एतेषु महाकाव्येषु ग्रहणयोग्यविषयाः सन्ति वा? रघुवंशराजानां जीवनानि समस्तसमाजानां कृते अनुकरणयोग्यानि। शैशवेभ्यस्तविद्यानां यौवने विषयैषिणां वार्धक्ये मुनिवृत्तीनां योगेनान्ते तनुत्यजां। बाल्ये विद्याभ्यासतत्पराः, यौवने सुखभोगतुष्टाः, वार्धक्ये वैराग्ययुताः, अन्ते योगेन शरीरत्यागिनः, ईदृशाः आसन् रघुवंशनृपाः। ऋषयः राजानश्च प्रजानां हितकारिणः सन्तः वैज्ञानिकतथ्यानाम् आधारेण कार्यरता भवन्ति स्म। राजानः सर्वैरपि प्रकारैः प्रजाः सेवन्ते स्म। प्रजाद्वारा स्वस्य वंशजानां पूर्विकभूपालानां गुणगानं शृण्वन्तः ते अन्ते एवमेव स्वेषां गुणगानमपि प्रजाः गायन्तु इति आशासते स्म। 19 सर्गयुतं रघुवंशम् अपूर्णमिति विद्वद्भिः विश्वस्यते। मूलकाव्ये 25 सर्गा आसन्, किन्तु तस्मिन् काले मुद्रणव्यवस्थायाः अभावात् मौखिककाव्यव्यवस्था एव शतशः वर्षेभ्यः अस्य काव्यस्य अध्ययनं प्रचलदासीत्। तथा एतत्पर्यन्तम् आगतस्य अस्य काव्यस्य 29 सर्गा एव अवशिष्टाः। अग्निवर्णस्य पुत्रस्य नाम अपि महाकाव्येऽस्मिन् न दृश्यते। प्रकृत्याः समाजस्य च अतीव हृद्यं वर्णनम् एवं कृत्वा हृदयान् विलोभयन्
कालिदासः काव्यस्य अन्तं दुःखपूर्णं कृतवान् अस्ति। इतिहासस्य कतिपयपुटानि कालान्तरे नष्टान्यभवन् प्रायः, परन्तु रघुवंशमहाकाव्यं खण्डितरूपेणापि अस्मान् आश्चर्येण स्तम्भयति। अस्माकं रसास्वादाय उपहृतमेकम् उत्तमम् अनवद्यं च साहित्यसाधनमस्ति रघुवंशम्। रघुवंशम् अस्मान् तत्कालं प्रति सङ्क्रामयति यस्मिन् काले महान्तः राजानः प्रजापालनैकरताः सन्तः संस्कारं ररक्षुः। श्रद्धया संस्कारं रक्षन्तः भाविसन्ततिपरम्परायै ते संस्कृतेः अमूल्यसम्पदं प्रददुः। परम्परा संस्कृतिमूल्यैः भरितं रघुवंशं न केवलम् अधीतीनां कृते परन्तु सामान्यजनानां कृते अपि तथा एव प्रेरणादायकमस्ति। को जानाति, अस्य काव्यस्य अध्ययनेन तदादर्शानाम् आचरणेन च वयमपि भाविनि काले कस्यापि महाकवेः भावनामुत्प्रेर्य काव्यलेखने तं प्रेरयेम।